प्रणम्य शिरसा देवं स्वयंभुं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुं रुद्रवर्म प्रवक्ष्यामि अङ्गप्राणस्य रक्षये अहोरात्रमयं देवं रक्षार्थं निर्मितं पुरा रुद्रो मे जाग्रतः पातु पातु पार्श्वो हरस्तदा शिरो मे ईश्वरः पातु ललाटं नीललोहितः नेत्रयोस्तम्भकः पातु मुखं पातु महेश्वरः कर्णयो पातु मे शम्भुर्नासिकायं सदाशिवः वागीशः पातु मे जिह्वामोष्टौ पात्वाम्बिकावतिः श्रीकण्ठः पातु मे गृहं बहुं चैव पिनाकधृत् हृदयं मे महादेव ईश्वरोऽन्यत्स्थानान्तरं नाभिं कटिं सवक्षः च पातु शर्व उमापति बहुमध्यान्तरं चैव सूक्ष्मरूपः सदाशिवः सर्वं रक्षतु सर्वेषु गात्राणि च यदाक्रमं वज्रं शक्तिधरं चैव पाशाङ्कुशधरं तदा खण्डशूलधरं नित्यं रक्षतु त्रिदेश्वरः प्रस्थानेषु पदे चैव वृक्षमूले नदीतटे सन्ध्यायां राजभवने विरूपाक्षस्तु पातु मां शीतोष्टदकालेषु तुहीनद्रुमकण्टके निर्मानुष्ये समे मार्गे त्राहिं वृषभध्वज रुद्रकवचं पवित्रं पापनाशनं महादेवप्रसादेन दुर्वासो मुनिकल्पितं ममाख्यातं समानेन न वयं विदन्ति क्वचित् प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनं विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां न भयं विदन्ते क्वचित् आपुत्रो लभते पुत्रं मोक्षार्थी मोक्षमाप्नुयात् त्राहि त्राहि महादेव त्राहि त्राहि त्रयामः त्राहि मां पार्वतीनादा त्राहि मां त्रिपुरान्तक पाशं कण्वाङ्गदिव्यास्त्रं त्रिशूलं रुद्रमेव च नमस्करोमि देवेश त्राहि मां जगदीश्वर शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे गमनागमने चैव त्राहि मां भक्तवत्सल त्वं चित्तं त्वं मानसं च त्वं बुद्धिस्त्वं परायणं कर्मणा मानसैवे च त्वं बुद्धिश्च यदा सदा ज्वरभयं छिन्दि सर्वज्वरभयं छिन्दि ग्रहभयं छिन्दि सर्वशत्रुनिवर्त्यापि सर्वव्याधिनिवारकम् अस्य रुद्रलोकं सगच्छति श्रीरुद्रलोकं सगच्छत्यो नमः इति श्रीस्कान्दपुराणे दुर्वाससूक्तं श्रीरुद्रकवचम् ఓం నమః శివాయ. తండ్రి, నేను ఎటువంటి తప్పులు చదివినా ఎటువంటి తప్పులు చేసినా నన్ను నువ్వు క్షమిస్తావని కోరుకుంటున్నాను తండ్రి, నన్ను క్షమించు. ఓం నమః శివాయ.